ॐ नहि ते क्षत्रन्न सहो न मन्युं वयश्च नामी पतयन्त आपुः नेमा आपो अनिमिषं चरन्तीर्नये वातस्य प्रमिनन्त्यभ्वम् अबुध्ने राजा वरुणो वनस्योर्ध्वं स्तूपं ददते पूतदक्षः नीचीनास्थुरुपरि बुध्न एषामस्मे अन्तर्निहिताश्केतव स्युः उरुं हि राजा वरुणश्चकार सूर्यायपन्थामन्वेतबाऊ अपदेपादा प्रतिधातवेकरुतापभक्ता हृदया विधश्चित् शतन्ते राजन् भिषजः सहस्रमुर्वीगभीरासु मतिष्ठे अस्तु बाधस्वदूरे निरृतिं पराचैः कृतं चिदे नः प्रमो मुग्ध्यस्मत् अमीयर्क्षा निहिता स उच्चानक्तं ददृश्रेकुह चिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकाशच्चन्द्रमा नक्तमेति तत्त्वा आयामि ब्रह्मानावन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेळमानो वरुणेह बोध्युरोषं समान आयुः प्रमोषीः तदिन्नक्तं तद्दिवा मह्यमाहुस्तदयं केतो हृद आविचष्टे शुनश्येपो यमह्वद्गृभीतः सो अस्मान् राजा वरुणो मुमोक्तु शुनश्येपो ह्यह्वद्गृभीतस्त्रिष्वादित्यन्द्रोपदेशु बद्धः अवैनं राजा वरुणः ससृज्याद्विद्वाँ अदब्धो विभोमोक्तुपाशान् अबतेहेलो वरुणनमोभिरवयज्ञेभिरीमहे हविर्भिः क्षयन्नस्मभ्यमसुरप्रचेता राजन्नेनां सिशिश्रथः कृतानि उदुत्तमं वरुणपाशमस्मदबाधमं विमध्यमं श्रथाय अथा वयमादित्यौ व्रते तवा नागसो अदितये स्याम हरिः ॐ